लोकानां इष्टदायक मां रक्ष कृपया देव संततिं मे तद प्रभो सन्मंगल तदोयास्तु सुखदो भुजगेश्वर सौमंगल्यं सुपुत्रं च दीर्घमायुः प्रयच्छ मे त्राहि महाभोगिन् सर्वोपद्रव दुःखितः संततिं देहि मे पुण्यां दृष्टां दीर्घदेहि मे दीर्घदेहिं प्रार्थना नमस्कारान् समर्पयामि। మళ్ళీ ఒకసారి చేతిలో అక్షంతలు यस्य पुण्याग्नानो ज्ञात्वा पूजा क्रियादिषु जीवनं सर्वोपकार्यादिषु तमच्युतम् मंत्रहीनं क्रियाहीनं भक्तिहीनं परमेश्वर यत्पूजितं मया देव परिपूर्णं तदस्तुते अनेन